अभिवादये अहमस्मि नारायण दत्त मिश्रः अत्र भवताम अत्र भवतीनां च स्वागतम डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः सिंहस्थनगर्याम उज्जयिन्यां प्रवर्तमाने दिवसत्रयात्मके विचारमहाकुंभे अद्य प्रधानमंत्री श्री नरेन्द्र मोदी श्रीलंकायाः राष्ट्रपतिश्च सहभागं भजिष्यतः जीवनस्य सम्यक् दशा जीवितुं सम्यक् मार्गः धर्म अध्यात्म विज्ञानेषु समन्वय साधना इत्यादयः सन्ति विचारमहाकुंभेस्मिन् विचारबिन्दवः गुरुवासरतः प्रवर्तमाने कुंभेस्मिन् ह्यः कृषिग्रामोद्योगैः सह पर्यावरण जलवायु विषयौ परिचर्चितौ श्रीलंकायाः राष्ट्रपतिः मैत्रीपाल सिरिसेना स्वीय द्विदिवसीय भारत यात्रायै ह्यः दिल्लीं सम्प्राप्तः असौ प्रधानमन्त्रिणं श्रीनरेन्द्र मोदिनम् अमिलत् असौ अद्य उज्जयिन्यां समायोज्यमानस्य विचार महाकुंभस्य समापन समारोहं सम्बोधयिष्यति मैत्रीपालस्य यात्रया भारत श्रीलंकयोर्मध्ये द्विपक्षीय सम्बन्धः सुदृढीभविष्यति इति आशास्यते अस्य मासस्य षोडशे दिनांके समायोज्यमानाय त्रिराज्यीय विधानसभा निर्वाचनाय प्रचाराभियानम् अद्य समाप्तिं यास्यति एतेषु त्रिषु राज्येषु तमिलनाडु राज्यस्य चतुस्त्रिंशदधिकद्विशत स्थानेभ्यः केरलस्य चत्वारिंशदधिकशतस्य स्थानेभ्यः अथ च पुदुचेर्याः त्रिंशत् स्थानेभ्यः क्षेत्रीय नेतृभिः सह विभिन्नदलानां राष्ट्रीय नेतारोऽपि प्रचाराभियाने सजवं संलग्नाः सन्ति संप्रति द्रुतवार्ता राज्यसभातः त्रिपञ्चाशत् सदस्याः ह्यः सेवानिवृत्ताः भावपूर्णे स्वप्रस्थानिके प्रधानमन्त्रिणा सह सर्वैः विशिष्ट नेतृभिः तदीय योगदानं स्मारं ते वर्धापिताः केन्द्रीय मन्त्रिमण्डलेन भारतस्य प्रथमा राष्ट्रिय बौद्धिक सम्पदाधिकार नीतिः अनुमोदिता यस्याः उद्देश्यमस्ति रचनात्मकस्य अभिनवस्य च भारतस्य निर्माणम् केन्द्रीय वित्तमन्त्रिणः अरुण जेटलिनः अनुसारेण नीतेः अस्याः सप्त उद्देश्यानि वर्तन्ते अष्टाधिकद्विसहस्रतमाब्दस्य मालेगांव विस्फोट प्रकरणे राष्ट्रियान्वेषणाभिकरणेन ह्यः अभियोगपत्रं पञ्जीकारितम् प्रकरणेऽस्मिन् साध्वीप्रज्ञां पञ्चजनान् च विरुद्धम् अभियोगः निराकृतः एतदतिरिच्य लेफ्टिनेंट कर्नल श्रीकांत पुरोहितं समेत्य सर्वान् दशाभियुक्तान् विरुद्धं मकोका इत्यन्तर्गताभियोगस्तावत् एनआईए द्वारा अपाकृतः उच्चतमन्यायालयेन आपराधिक मानहानि प्रावधानस्य भारतीयदण्डसंहितातः निराकरणपरामर्शः अस्वीकृतः न्यायमूर्ती दीपकमिश्रः प्रफुल्लपन्तश्च उक्तवन्तौ यत् अभिव्यक्तिस्वातन्त्र्यस्य अधिकारः न कथमपि समापनीयः निरंकारी बाबा हरदेव सिंह कनाडादेशे एकस्यां मार्गदुर्घटनायां पञ्चत्वं गतः तस्य निधनात् अशेषे हि विश्वे तस्य भक्तेषु शोकः परिव्याप्तोऽस्ति प्रधानमन्त्रिणा मोदिनापि तस्य निधनमुद्दिश्य शोकः प्रकटितः बिहार विधान परिषदा निलंबितया जेडीयू दलीय सदस्यया मनोरमा दिव्या गया जनपदस्य एकस्मिन् स्थानीय न्यायालये अग्रिम प्रतिभूति याचिका प्रस्तुता सा मद्य निषेध विधेयकोल्लंघनाभियोगे निग्रहणं प्रतिरोद्धुं पलायिता वर्तते बिहार राज्ये ह्यः वरिष्ठ पत्रकारस्य एकस्य गोलिका प्रहरणेन हत्या जाता दुर्घटनायाः अनन्तरं आरक्षिबलं विधिव्यवस्था प्रवर्तनाय सजवं विद्यते पञ्चराज्येषु विधानसभा निर्वाचनक्रमे निर्वाचनायोगेन तमिलनाडु प्रदेशे अद्यावधि सर्वाधिक धनं परिगृहीतम् धनमिदं शतकोटि रूप्यकेभ्यः अधिकं वर्तते हरियाणा राज्ये जाटा रक्षणान्दोलनक्रमे सम्भूतहिंसा प्रकरणे अधिकारिणां भूमिकाम् अन्वेषयितुं संघटितया प्रकाशसिंह परिषदा स्वीय प्रतिवेदनं प्रस्तुतं यस्य आधारेण शीघ्रातिशीघ्रं कार्यप्रवर्तनं स्यात् इत्यनुमीयते श्वः रविवासरे दिल्ली नगर निगमस्य त्रयोदश स्थानेभ्यः उपनिर्वाचनं भविष्यति एतदर्थं चतुर्नवति प्रत्याशिनः प्रचाराभियाने सजवं तत्पराः डीडी न्यूज दर्शकाः सविनयं ज्ञाप्यन्ते यत् वार्तावली इति साप्ताहिक संस्कृत कार्यक्रमस्य प्रसारणम् अद्य सायं सार्धसप्तवादने भविष्यति एतस्य च पुनः प्रसारणं रविवासरीय मध्याह्ने सार्धद्वादशवादने भविष्यति गर्मियों की छुट्टियों में कोलकाता घूमने जा रही हूँ अरे वाह
अब इस वाक्य को हम संस्कृत में बनाना सीखते हैं। अहम ग्रीष्मावकाशे भ्रमणाय कोलकाता नगरम गच्छामि। एक लड़की को देखा तो ऐसा लगा जैसे खिलता गुलाब जैसे। वार्ता संस्करण में तत् संपद्यते अधुना अभिनव वार्ता भी सह पुनः उपस्थास्यामः। भूयात्तावत् शुभम मंगलम।